हरिः शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथनम्। हरिः। विश्वं विष्णु वषट्कारो भूत भव्यभवत् प्रभु भूतकृत् भूतभिर्भावो भूतात्मा भूतभावन पूतात्मा परमात्मा च मुक्तानां परमागति अव्यय पुरुष साक्षी क्षेत्र गोचर एव च योगो योग विदां नेता प्रधान पुरुषेश्वर नारसिंह वपु श्रीमान् केशव पुरुषोत्तम सर्व सर्व शिवस्थाणुर्भूतादिनिधिरव्यय सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वर स्वयम्भू शम्भुरादित्य पुष्कराक्षो महासुन अनादिनिधनो धाता विधाता धातुरुत्तम अप्रमेयो ऋषिकेश पद्मनाभोमर प्रभु विश्वकर्मा मनुस्त्वष्टा थविष्ट थविरो ध्रुव अग्राय शाश्वत कृष्णो लोहिताक्ष प्रतर्दन प्रभुत्रिक्ष्ककुब्धाम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदन ईश्वरो विक्रम धन्वी मेधावी विक्रम क्रम अनुतमो दुरादर्श कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्मा विश्वरेता प्रजा भव असम सर्वव्याल प्रतय सर्वदर्शन अज सर्वेश्वर सिद्ध सिद्धि सर्वाधिरच्युत विषकपिरमेयात्मा सर्वयोग विनिश्रित वसुर्वसुमना सत्य समात्मा समित सम अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृति रुद्रो बहु शिरा प्रभु विश्वयोनि शुचिश्रवा अमृत शाश्वत स्थाणुर्वारारहो महातवा सर्वज्ञ सर्वविद भानु विश्वक्सेना जनार्दन वेदो वेदो वेदव्यङ्गो वेदाङ्गो वेदविद कवि लोकाध्यक्ष सुराध्यक्ष धर्माध्यक्ष कृताकृत चतुरात्मा चतुर्व्यूह चतुर्द्रंष्ट चतुर्भुज वाजिष्णुर्भजनं भोक्ता सहिष्णुर्जगदादिज अनुग विजय जेता विश्वयोनि पुनर्वसु उपेन्द्रो वामनो प्रांशु अमोघ सुचिरुरचित अतीन्द्र संग्रह सागरोधितात्मा नियमो यम वैदो वैदो सदा योगी विरहा माधवो मधु अतीन्द्रियो महामायो महोत्साहयो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाधृति अनिदेश वपु श्रीमान् अमेयात्मा महाधृतिः महेशवासो महिवर्त श्रीनिवास स्वां गति अनिरुद्ध सुरानन्दो गोविन्दो गोविदाम्पति। मरीचि धर्मनो हंस सुपर्णो भुजगोत्तम हिरण्यनाभ सुतपा पद्मनाभ पप्रजापति अमृतु सर्वदिक्सिंह सन्दाता सन्धिमान् स्थिरः अजतुर्मसणो शास्ता वृषुदात्मा सुरारि गुरुर्गुरुत्तमो धाम सत्य सत्य पराक्रमः निमिषो निमिष स्रग्भि वाचस्पतिरुदारधि अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरण सहस्रमूर्धा विश्वात्मा सहस्रसात् सहस्रपात् आवर्तनो निवित्तात्मा संवृत सम्प्रमर्दन असंवर्तको वहिन् अनिलो धरणीधर सुप्रसाद प्रसन्नात्मा विश्वसिद्ध विश्वभुद् विभु सत्कर्ता सत्कृत साधु जग्गु नारायणो नरः असंख्याय प्रमेयात्मा विशिष्ट शिष्ट किच्छुचि सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधन वृषाहि वृषभो विष्णु वृषपर्वा वृषोदर वर्धनो वर्धमानस्य विभक्ति श्रुति सागर सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु नैकरूपो बृहद्रूप शिविष्ट प्रकाशनम् ओजस्तेजो धुतिधर प्रकाशात्मा प्रतापन रिद्ध स्पष्टाक्षरो मन्त्र चन्द्रांशु भास्कर धुति अमृतांशु भव भानु शशिबिन्दु सुरेश्वर औषधं जगत सेतु सत्यधर्म पराक्रम भूत भव्य भवन्नाथ पवनो पावनो नल कामः कामकृत कान्त काम काम प्रद प्रभु युगाधिकृत युगावर्तो नैकमायो महासन अदृश्य व्यक्तिरूपस्य सहस्र जिदनन्तजित् इष्ट विशिष्ट शिष्टेष्ट श्रीखण्डिनो नहुसो वृष क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महिर्धर अच्युत प्रथित प्राणो प्राणदो वासवानुज अपां निधिरधिष्ठानम् अप्रमत प्रतिष्ठित स्कन्द स्कन्दधरो धूर्यो वरदो वायुवाहन वासुदेवो बृहद्भानु आदिदेव पुरन्दरः अशोकस्थारणस्थार शूरशौरिजनेश्वर अनुकूल सथावर्त पद्मी पद्मनिवेक्षण पद्मनाभो रविन्दाक्ष पद्मगर्भ शरीरभृत् महाद्रिरिद्धो विद्यात्मा महाक्ष्यो गरुडध्वज अतुल सर्वो भीम समयज्ञो हविर्हरि सर्वलक्षण लक्षणीयो लक्ष्मीवान् समितञ्जय विक्षरो रोहितो मार्गो हेतुर्दामोदर सह महिधरो महाभागो वेगवान् विदासन उद्भव सोवणदेव श्रीगर्भ परमेश्वर करणं कारणकर्ता विकर्ता गहनो गुह व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुव परिद्रुयि परमस्पष्ट तुष्टपुष्ट सुवेक्षण रामो विरामो विराजो मार्गो नेयो नयो नय वीरशक्तिमतां श्रेष्ठो धर्मो धर्म विदुतम वैकुण्ठ पुरुष प्राण प्राणद प्रणव पृथु हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुरधोच्छज ऋतुसुदर्शन काल परमेष्टि परिग्रह उग्र समसरो दक्ष विश्रामो विश्वदक्षिण विस्तारस्थावरस्थाणु प्रमाणं बीजं व्ययम् अथनथो महाकोशो महाभोगो महाधन अनिर्विन्नथ विष्णोभोर्धर्मयुप महामख न क्षेत्रे नेमि न क्षेत्रे क्षम क्षाम समेहन गयुज्यो महायस्य क्रतु सत्रं सतां गति सर्वदर्शि विमतात्मा सर्वज्ञानमुत्तम सुव्रत सुमुख सूक्ष्म सुघोष सुखद सुहित मनोहर जित क्रोधो वीरवाहो वीरधारण स्वापन स्वावसो व्यापी नैकात्मा नैक कर्मकृत वसरो वसलो वस्सी रत्नगर्भो धनेश्वर धर्मगुप्त धर्मकृत धर्मी सद सत् क्षरमक्षरम्। अभिज्ञाता सहस्रांशो विधाता कृतलक्षण गवस्तिनेमि सत्त्वस्थ सिंहो भूतमहेश्वर आदिदेवो महादेवो देवोऽसौ देवविद् गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातन शरीरभूत भृद्भोक्ता कपीन्द्रो भूरदक्षिणः। सोमपो मृतप सोम पुरजित पुरुष तम विनयो जय सत्यसङ्गो दर्शाः सत्वन्तापति जीवो विनीयता साक्षी मुकुन्दो मित विक्रम अम्बो निधिरनान्तात्मा मयोदधिशयन्तकः अजो महार्य सौभाव्य जित मित्र प्रमोदन आनन्दो नन्दनो नन्द सत्यधर्म त्रिविक्रम महर्षि कपिलाचार्य कृतज्ञो मेदिनीपति त्रिपारदर्शी तथाध्यक्ष महाशृङ्ग कृतान्तकृत महावाराहो गोविन्द सुषेण कनकाङ्गी योग विरोगहनो गुप्तश्चक्र गदाधर। वेदासाङ्गजित कृष्णो दृढसङ्कर्ण अच्युत वरुणो वारुण वृक्ष पुष्कराक्ष्यो महामनः भगवान् भगवानन्दी वनमाली हलायुध आदित्य ज्योतिरादित्य सहिष्णुर्गति सतम सुधन्वा खण्ड परशु दारुणो द्रविण प्रद द्रिवस्प्रेक् सर्वदिग्न्यास वाचस्पतिर्यो निज त्रिसाम सामग साम निर्वाणं वेशज विषक् सन्न्यासकृतं शान्तोष निष्ठा शान्तिपरायणं शुभाङ्ग शान्तिद स्रष्टा कुमद कुबलेशय गोहितो गोपतिर्गोप्ता वृषभाक्ष विश्वप्रिय अनिबति निमित्तात्मा संक्षिप्ता क्षमकृच्छिव श्रीवत्सवत्सा शिवास श्रीपति श्रीमताम्बरः श्रीध श्रीश श्रीनिवास श्रीनिधि श्रीविभावन श्रीधर श्रीकर श्रेय श्रीमान लोकात्रयस्र स्वच्छ सङ्ग सतानन्दो नन्दी ज्योतिर्गणेश्वर विजितात्मा विदेतात्मा सत्कृति छिन्न संशय उदीर्ण सर्वतच्छ चसु अनिश शाश्वत स्थिर भूषयो भूषण भूति विशोक शोकनाशन अर्चि समान चर्चित कुम्भो विशुद्धात्मा विशोधन अनिरुपतिरथ प्रदुम्नमित विक्रम काले नेमि हावीर सुर सौरि जनेश्वर त्रिलोकात्मा त्रिलोकेश केशवा केशिहा हरि कामदेव कामपाल कामिकान्त कृतागम अनिदेश्य बपु विष्णु वीरोनन्तो धनञ्जय ब्रह्मण्यो ब्रह्मकृत ब्रह्म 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 विवर्धन ब्रह्मविद ब्रह्मणो ब्राह्मी ब्रह्मज्ञो ब्रह्मण प्रिय महाक्रमो महाकर्म महातेज महारोग महाक्रतु महायज्वा महायज्ञो महाहवि स्तव्य स्तव्य प्रिय स्तोत्रम स्तुति स्तोतारण प्रिय पूर्णपुर्यता पुण्य पुण्य कीर्तिरनामयः मनोजवस्थित करो वसुरेता वसुप्रद वसुप्रदो वसुदेव वसुर्वसुमना हवि सद्गति सत्कृति सत्ता सद्भूति सत्परायण सुरसेना यदुश्रेष्ठ सन्निवास सुयामुन भूत वासु वासुदेव सर्व सुनील नयो नलः द्रपदा द्रपदो दीप्त दुर्धरा थापराजित विश्वमूर्तिर्महामूर्तितीत मूर्तिरमूर्तिमान् अनेक मूर्ति रव्यक्त शतमूर्ति शताननम् एको नैको सबक किं यदपद मनुत्तम लोकबन्धु लोकनाथ माधवो भक्तवत्सल सुवर्णो वर्णो हेमाङ्गो गारङ्गश्चन्दनान्दगी वीरहां विषमशून्यो धितश्चिरश्चलः अमानिमान धुमान्य लोकस्वामी त्रिलोकधित् सुमेधां मेधाजोधन्य सत्यमेधा धराधर तेजो वृषो दुतिधर सर्वशस्त्रविताम्बरः पग्रहो निग्रहो व्यग्रहो नैकशृङ्गो गदाग्रज चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गति चतुरात्मा चतुर्भाव चतुर्वेद वेदिकवाक् समवतो निवृत्तात्मा दुर्जयो दूरतिक्रम दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिह शुभाङ्गो लोकसारङ्ग सुतन्तु तन्तुवर्धन इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमं भव सुन्दर सुन्दरत्ननाभ सुलोचन अर्को बाजसन शृङ्गी जयन्त सर्वे जय सुवर्ण बिन्दुर शोभ्य सर्वभागी सुरेश्वर महाहदो महागतो महाभूतो महानिधि कुमुद कुन्दर कुन्द पर्जन्य पावनो नील अमृतांशु मृतवपु सर्वज्ञ सर्वतोमुख सुलभ सुव्रत सिद्ध शत्रुजी शत्रुतापन न्याग्रदो दुमरो स्वस्थ चाडुरान्ध्र निशोधनं सहस्रार्चि सप्तजिव्य सप्तैदा सप्तवाहन अमूर्तिरनगो चिन्त्यो भयकृत भयनाशन अरुर्बृहत् कृशस्थूलो गुणभिन्न गुणो महान् अदिद्र सोदिद्र स्वास्य प्रवंशो वंशवर्धनं भारवृत् कथित योगी योगी स सर्वकामद आश्रम श्रमण साम सुपर्णो वायुवाहन धनुर्धरो धनुर्वेदो दण्डोदमियतादम अपराजित सर्वशयो नियन्ता नियमो यमः सात्ववान् सात्विक सत्य सत्यधर्मपरायण अभिप्राय प्रियाहोर्य प्रियकृत प्रीतिवर्धन विहाय सद्गतिर्ज्योति सुरुचिर्भूतभुग्भुः रवि विरोचन सूर्य सविता रविलोचन अनन्तो भूत भुग्भोक्ता सुखदो नैकदो ग्रज अनिर्भिन्न सदा मर्षि लोकाधिष्ठान मदभूतः सनात्य सनातनतम कपिल कपिल व्यय स्वस्तिदा स्वस्ति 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 भुक् स्वस्ति दक्षिणम् अरौद्री कुण्डली चक्री विक्रम योजित शासनम् सप्तातिक सप्त सह शिशिर सर्वरीकर अक्रूरते सलो दक्ष्यो दक्षिण क्षमिणाम्बर विदुतमो वीतभय पुण्यश्रवण कीर्तनम् उत्तरणो दुष्कृतिः पुण्यदो स्वप्ननाशनम् वीरः रक्षण सन्तो जीवन परिवस्थितम् अनन्तरूपो नन्त श्री जितमन्युर्भयापः चतुरसो गवीरात्मा विदिशो व्यादिशो दिश अनिर्दिवोर्वुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादि भीमो भीम पराक्रम आधार निलयो धाता पुष्पाहास प्रजागर उद्वर्ग सत्पथाचार प्राणद प्रणव पण प्रमाणं प्राणनिलय प्राणवित् प्राणजीवन तत्त्व तत्त्वविदेकात्मा जन्म मृत्यु जरातिगः भूर्भुवस्वतरुस्तार सविता प्रपितामह यज्ञ यज्ञ पति यज्वा यज्ञाङ्गो यज्ञवाहन। यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुग् यज्ञसाधन यज्ञान्तकृत् यज्ञगुह्यम् अन्नमन्नान्द एव च। आत्मयोनि स्वयं जातो वैखान सामगायन देवकी नन्दन स्रष्टा क्षितिज पापनाशन शङ्खभिन्नन्दकी चक्री साङ्गधन्वा गदाधर रथाङ्गपाणिरसोऽभ्य सर्वपरारणायुध सर्वपरारणायुध। ॐ नम इति वनमाली गदी साङ्घ्री शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णु वासुदेवो विरच्यतु।